विफलान्यानि शास्त्राणि विवादस्तेषु केवलं प्रत्यक्षं ज्योतिषं शास्त्रं चन्द्रार्कयति साक्षिणम्। नमस्वाय सभापतिभ्यश्च। अहम् अस्मि हिमांशु। अहं शास्त्री प्रथमवर्षस्य ज्योतिषविभागस्य छात्रोऽस्मि। इदानीम् अहं प्रथमादि बालकस्य प्रथमादि मासदन्तविषये किञ्चित् वदामि। तर्हि मुहूर्तचिन्तामणिग्रन्थे एकं श्लोकम् अस्ति। मासे चेत् प्रथमे भवे शतशनो बालो विनश्ये स्वयं हन्यासक्रमतोऽनुजात भगिनी मातृग्रजाद्वानिके षष्ठादो लभते हि भोगमतुलं ताता सुखं पुष्टताम् लक्ष्मी सौख्यमतो सदशनो वोढं सपित्रादिहा। अस्मिन् श्लोके रामदेवज्ञ उक्तवान् कोऽपि जातकस्य प्रथमादि एवं 12 मासपर्यन्त दन्तः आगच्छति, तस्य बालकस्य कृते तस्य भगिनी मातृ तातः एवं तस्य शरीरस्य कृते किं किं भविष्यति, एवं शुभं भविष्यति अशुभं भविष्यति, अस्य विषये शुभाशुभ फल रामदेवज्ञ उक्तवान्। मासे चेत् प्रथमे भवे शतशनो बालो विनश्ये स्वयम्। अस्य प्रथमपङ्क्ति अस्ति कि बालकस्य जातकस्य बालिकयाः कोऽपि जातकस्य प्रथम मासे दन्तः आगच्छति, तस्य स्वयमेव शरीरस्य स्वयमेव प्राणस्य नाशः भविष्यति। एवं द्वितीयमासे यदि दन्तः आगच्छति, तस्याः कनिष्ठभ्रातः कृते दुःखं भविष्यति। एवं तृतीयमासे दन्तः आगच्छति, तस्य जातकस्य भगिन्याः कृते अरिष्टं भविष्यति। एवं चतुर्थमासे दन्तः आगच्छति, तस्य मातृ कृते अशुभम् अरिष्टं भविष्यति। एवं पञ्चममासे दन्तः आगच्छति, तस्य ज्येष्ठभ्रातः कृते अरिष्टं भविष्यति। अस्य एकं प्रश्नं वर्तते कि यदि बालकस्य प्रथमः शिशुः अस्ति, कोऽपि जातकस्य तस्य प्रथमः शिशुः अस्ति, तस्य तो भ्रातृ नास्ति, भगिनी नास्ति, तो अस्याः भविष्ये कोऽपि भ्रातः भगिनी भविष्यति, तस्य कृते अरिष्टं भविष्यति। 1 मासतः 5 मासपर्यन्तं जातकस्य भगिनी मातृ स्वयं अग्रजाः कृते अरिष्टं भविष्यति। एवं तृतीयपङ्क्ति अस्ति। षष्ठादो लभते हि भोगमतुलं ताता सुखं पुष्टताम्। षष्ठं मासे यदि जातकस्य दन्तः आगच्छति, तस्य जातकस्य स्वयं शरीरस्य अतुलनीयः सुखं प्राप्तं भविष्यति। एवं ताता सुखं पुष्टताम्। सप्तममासे यदि दन्तः आगच्छति, तस्य तात इत्युक्ते पितुः, तस्य पितुः कृते शुभं भविष्यति। एवं अष्टममासे यदि दन्तः आगच्छति, तस्य धनप्राप्ति भविष्यति। भविष्यकाले धनस्य अभावः न भविष्यति, सम्यक्तया जीवनं पूर्णं करिष्यति। एवं नवममासे यदि जातकस्य दन्तः आगच्छति, तस्य लक्ष्मी प्राप्ति
लक्ष्मीप्राप्ति लक्ष्मीप्राप्तिः भविष्यति। एवं एकादश एवं द्वादश मासे दन्तः आगच्छति, तस्य सौख्यं तस्य जातकभविष्यकाले सौख्यं सुख इत्युक्ते कोऽपि चिन्तायाः न भविष्यति। एवं द्वादश मासे यदि दन्तः आगच्छति तस्य धनसम्पत्तिः युक्तः जातकस्य भविष्यति। अस्य श्लोकस्य माध्यमेन बालकस्य बालिकायाः दन्तविषये अहं वदितवान्। धन्यवादः।